ऐतिहासिक काव्यानि कवत इति कविः कविः कर्म काव्यं तत्र मूलतो दृश्य श्रव्य भेदाद् द्विविधं दृश्यं तत्राभिनेयं श्रव्यं तु पाठ्यम् एव गद्य पद्य मिश्र भेदाद् परं त्रिविधं तत्रापि महाकाव्य खंडकाव्य मुक्तकादि भेदात् पद्य काव्यम अनेक विधम कथा आख्यायिकादि भेदात् गद्य काव्यमपि बहुविधम मिश्रंच चंपो विरुद्ध करंभकादि भेदात् अनेक विधम तत्र रामायणं महाभारतं च ऐतिहासिक काव्यत्वेन सम्मते स्तः तयोः रामायणं हि महर्षि वाल्मीकिर्कृतिः महाभारतं तु मुनिद्वैपायनस्य वाल्मीकेः स्थितिकालविषये वक्तुं तु नैव पार्यते तथापि एतदनुमीयते यस्य महर्षिर्व्यासादपि पूर्ववर्ती इति महाभारते हि वाल्मीकेस्तदा बद्धरामायणस्य च चर्चा दृश्यते एतावत्तु निश्चितम् एव यद् रामायणस्य कथाः ब्राह्मणकालादपि प्राचीनतरा कामं तस्याः काव्यरूपत्वं तदपेक्षया त्वर्वाचीनतरम् एव तथ्यम् एतत् वाल्मीकिरामायणे एव स्वीकृतम् अस्ति कथनेनानेन इक्ष्वाकूणामिदं तेषां राज्ञां वंशे महात्मनं महदुत्पन्नाख्यानं रामायणम् इति श्रुतम् अयोध्या नाम नगरी तत्रासीत् लोकविश्रुतः तान् तु राजा दशरथो महाराष्ट्रविवर्धनः रामायणस्य रचनासमय महर्षि वाल्मीकि विरचित रामायण लौकिक संस्कृत भाषाया आदिकाव्यम् अस्ति अस्यः रचनाकालः 600 ईस्वीपूर्वं मन्यते अस्मिन् महाकाव्ये मर्यादा पुरुषोत्तमस्य भगवतः रामचन्द्रस्य चरितं समुपवर्णितम् अस्ति सप्तकाण्डेषु उपनिबद्धम् इदं महाकाव्यं भारतीयसंस्कृतिः सभ्यतायाश्च आदर्शान् प्रस्तौति अत्र मातुः पितुः पुत्रस्य भ्रातुः पत्न्याः भर्तृमित्रस्य सेवकस्य च आदर्शचरित्राणि उपनिबद्धानि रामायणस्य काव्यसौन्दर्यम् महर्षि कुलपति त्रिकालदर्शी आदिकविः प्राचेतसो वाल्मीकिः देवर्षि नारदं श्रुत्वा भगवतो रामचन्द्रस्य आलोकसामान्यगुणान् देवर्षि वर्णितामेव रामकथाम् उपजीवीकृत्य क्रौञ्च द्वन्द्ववियोगार्थ श्लोकात्मक शोकोद्गारम् एव व्याजीकृत्य परमेष्ठिनः प्रेरणाया महर्षि वाल्मीकिः रामकथां निबन्ध तदिदं 24 वाल्मीकीयं रामायणं भूतलस्य अद्य महाकाव्यं वर्तते इदमेव महाकाव्यं लक्ष्यीकृत्य अग्निपुराणे काव्ये स्फुरदलङ्कारं गुणवददोषवर्जितम् इति काव्यलक्षणम् अभिहितम् आचार्यो मम्मटो अपि तथैव आह तद्दोषौ शब्दार्थो सगुणावान् अनलंकृति पुनः व्याप्ति इति काव्य प्रकाशे
रामायणकाव्यमिदं करुणरसप्रधानं वर्तते। अत एव अत्र करुणः एव रसो अङ्गीरसः। तद्व्यतिरिक्तः अन्यरसः तस्याङ्गभूतः। रामायणकाव्यमिदं समालोचयता ध्वनिकारेण आनन्दवर्धनाचार्येण अप्यभिहितं तया च आदिकविर्वाल्मीकेः नियतसहचरी विरहकातर क्रौञ्चाक्रन्दजनितः शोक एव श्लोकतया परिणतः। शोको हि करुणा स्थायी भावः। श्रीरामायणस्य सद्धर्मोपदेशाः प्रख्याततमाः सन्ति। एतस्मादेव कारणात् साहित्यदर्पणकारेण अभिहितं रामादिवत् प्रवर्तितव्यं न रावणादिवत्। कृत्याकृत्यः प्रवृत्तिनिवृत्तिः इत्यादिः मातापितृः सेवापतिशुश्रूषादिकानां सद्धर्माणां विषये रामायणस्य सीतारामादिकः निदर्शनाभूताः। लक्ष्मणभरतयोः भ्रातरि श्रद्धावैपुल्यः प्रख्यातम् एव लोके। तपः स्वाध्यायनिरतं तपस्वी इत्यादि श्लोकेन प्रारब्धस्य वाल्मीकीयरामायणस्य जपतपसोः प्राधान्यस्यालापः केनापि कर्तुं न शक्यते। अनेकेषु पुराणेषु रामायणस्य माहात्म्यम् अपि गीतं। महाभारते द्रोणपर्वण्यपि महर्षे वाल्मीकिर्नामोल्लेखः पुरस्मरं वाल्मीकि एकः श्लोकः समुपलभ्यते। अपि चायं पुरा गीतः श्लोको वाल्मीकिना भुवि न हृन्तव्या स्त्रियश्चेति यद्ब्रवीषीदमवङ्गमम्। सर्वकालं मनुष्येण व्यवसायावता सदा पीडाकरं मित्राणां यच्च कर्तव्यमेव तत्। अग्निपुराणे अपि नारदवाल्मीकिसंवाद निर्देशपूर्वकं रामायणकथायाः सारांशः संग्रहीतो दृश्यते। एवमेव स्कन्दपुराणे पद्मपुराणे चापि रामकथा संग्रहीता वर्तते। महाकवि कालिदासस्तु रामायणम् एव उपजीव्यम् अकरोत् रघुवंशमहाकाव्यम्। अत एव सः रघुवंशमहाकाव्यस्य 14 सर्गे प्राह सोऽनुव्याहृणाद्भूयः शोकः श्लोकत्वमागतः। तथैव चाह ध्वन्यालोककार आनन्दवर्धनाचार्यः काव्यस्य आत्मा स एवार्थस्तथा चादिकविः पुरः क्रौञ्चद्वन्द्ववियोगोत्थ शोकः श्लोकत्वमागतः। उत्तररामचरितप्रणेता महाकवि भवभूतिरपि प्राचेत सस्यैवोपजीव्यतां समुद्घोषयन् प्राह। उत्तररामचरितस्य 2 अङ्के मुनयस्तमेव पुराणब्रह्मवादिनं प्राचेत समदृशी उपासते। एताभ्यो व्यतिरिक्ताः अपि बहवः टीकाः सन्ति
श्रीरामायणस्य रामायणकाव्यमिदं करुणरसप्रधानं वर्तते। अत एव अत्र करुण एव रसो अङ्गीरसः। तद्व्यतिरिक्ता अन्ये रसाः तस्याङ्गभूताः। अनेन प्रकारेण रामायणे महाकाव्यस्य सर्वे गुणाः सन्ति इति सिद्धम्। महाभारतं हि द्वितीयं भारतवर्षस्य राष्ट्रीयमहाकाव्यम्। अस्य प्रणेता कृष्णद्वैपायनो व्यासः। इदं हि जयसंज्ञकस्य इतिहासस्य भारतसंज्ञकस्याख्यानस्य च सङ्ग्रहत्वान् महाभारतम् इति कथितं। यथोक्तं महत्वात् भारतात् च महाभारतम् उच्यते। महाभारतस्य प्रणयनं रामायणात् बहुकालानन्तरं सञ्जातं दृश्यते। उभयोरपि ग्रन्थयोः हि सांस्कृतिको भेदः भूयासामेव कालम् अपेक्षते। न हि स्वल्पेन समयेन सह शक्यसम्भवः। रामायणे हि यस्त्यागः स महाभारते ग्रहणपरायणतायां परिवर्तितः। शक्तोऽपि रामो राज्यं तृणवत् त्यक्त्वा पितुराज्ञया वनं गच्छति। यदशक्तोऽपि दुर्योधनः पाण्डवानां दायमेवापहरति। रामायणे हि बहुपत्नीता अपरिहार्यकारणे एव मता। महाभारते तु सामान्यरूपेणैव न केवलं सा अपि तु बहुभर्तृता अपि। एतादृशो विपर्यासो न कदाचिदपि स्वल्पकाल संभवः। तथापि ज्येष्ठभ्रात्रादरः प्रजारञ्जनं राष्ट्ररक्षा परम्परानुपालनं चेति प्रभृति संस्कारास्तु यथावत् प्रचलिता अपि दृश्यन्ते। यथा न राज्ञां यत्र पीडा स्यान्नाश्रमाणां विनाशनं सदेशो दृश्यतां सौम्य नापराध्यामहि यथा। भारतस्य मनीषिभिः दीर्घकालिकपरम्परातः सुचिन्तितायाः जीवनधारायाः सर्वाङ्गीव्याख्याः सर्वोत्कृष्टः प्रतिनिधिग्रन्थो महाभारतं वर्तते। महर्षि बादरायणस्य विज्ञानभूम्नः सर्वोत्तमरत्नमिति यत्र सम्पूर्णभारतीयं जीवनं भवत्यावलोकितम्। महाभारतम् एक एव ग्रन्थः वेदविज्ञानस्य पुराणसाहित्यस्य इतिहासस्य महाकाव्यस्य धर्मग्रन्थस्य सामाजिक-सांस्कृतिक-चेतनायाश्च प्रतिनिधिग्रन्थो वर्तते। अस्मिन् ये केचन अपि विषयाः वर्णिताः तेषां सर्वेषां चरमेव काष्ठा दृश्यते। अस्य ग्रन्थस्य प्रधानो रसः शान्तो वीरश्चाङ्गम्। असौ हि भौतिकजीवनस्य तुच्छतां निदर्शनमुखेन प्रतिपाद्य मोक्षं प्रति सर्वेषां मनोनुकूलयति इति सिद्ध्यत्वे वास्य शान्तप्राधान्यम्। असौ हि भारतीयसंस्कृतेर्विश्वकोशः। अत्र हि चत्वारः एव पुरुषार्थाः साङ्गोपाङ्गं साधिता अन्ते च मोक्षस्य सर्वोपरित्वम् अपि साधितम्।
सर्वेषामपि वर्णानाम् आश्रमाणाञ्च समानरूपेण ग्राह्यो असौ ग्रन्थो धर्मस्य नित्यत्वं कामार्थयोर्नित्यत्वञ्च प्रतिपादयति। तेनैवासो पंचमो वेदः कथितः। अस्य हि अशीतितमो भाग उपदेशपरकः, शेषभाग एव कथावस्तुपरकः इति असौ आचारशास्त्ररूपेणापि गृह्यते। शान्तिपर्वणि प्राधान्येन राजधर्मः प्रतिपादितोऽस्ति। तदनुसारेण राज्यं हि नराणां जीवनस्थितये अपरिहार्या संस्था। यदि राज्यं न स्यात् तदा मास्यो न्यायः प्रवर्तते। वैदिक लौकिको उभययोः संघर्षमय कालस्य अधिकाराणां परिसीमनार्थं महाभारतं संधिपत्राणि वर्तते। महाभारतस्य वास्तविकम् उद्देश्यं मनुष्यजातेः भौतिकजीवनस्य निस्सारता प्रदर्शनपूर्वकं मोक्षमार्गस्योपदेशो वर्तते। महाभारतस्य अन्तराले एव श्रीमद्भगवद्गीता, विष्णुसहस्रनाम, अनुगीता, भीमस्तवराजः, गजेन्द्रमोक्षः च इति पंचरत्नानि सन्ति। अस्मिन् महाग्रन्थे आध्यात्मिक, राजनीतिक, साहित्यिक, सामाजिक, धार्मिक, ऐतिहासिकानां विषयाणां बीजानि विकीर्णानि सन्ति। अत एव अस्य महत्त्वं प्रकाशयन् महर्षि कृष्णाद्वैपायनः प्राह, यदि हास्ति तद् अन्यत्र यन्ने हास्ति न भारते। रामायण महाभारतयोः कतिपयेषु पक्षेषु सादृश्यम् अपि दृश्यते, कतिपयेषु तु वैपरीत्यम् अपि। उभयोः एव वनवासकथाः प्रभावोत्पादिका। रामायणे हि रामः पितुराज्ञया 14 वर्षाणि वने यापयति। तथैव महाभारते अपि द्यूतपराजिताः पाण्डवाः। रामायणे हि सीताम् अधिकृत्य विवादः प्रवर्तते। महाभारते द्रौपदीम् अधिकृत्य। रामायणे वर्णितं भ्रातृप्रेम महाभारते अपि स्वस्वपक्षे समुपवर्णितं दृश्यते। वने रामं सीता लक्ष्मणश्चानुव्रजतः तथैव महाभारते युधिष्ठिरं भीमादयो द्रौपदी च दुर्योधनं दुःशासनादयः। रामराज्ये स्थितिः युधिष्ठिरराज्ये स्थितिः च उभया अत्र दर्शरूपेण चित्रिता अस्ति। उभयस्मिन्नेव राक्षसानाम् अवस्थितिः वर्णिता। यथा हि रामादीनां यज्ञादुत्पत्तिः तथैव द्रौपद्याः अपि राष्ट्रीयराज्यस्थितेर्वर्णनम् उभयत्र समानम् एव, किन्तु नैतावदेतदवधेयं यन्नास्ति तयोः किञ्चिदप्य सादृश्यम् इति। रामायणस्य कथा सुसम्बद्धा यदा महाभारतस्तथा सा सम्बद्धा सङ्ग्रहमात्ररूपा। प्रथमस्मिन्नेक एव नायको परस्मिन् बहवो नायकाः। आद्ये हि संस्कृतिगतैकताः
द्वितीये तु तत्रानेकता। आद्ये हि धर्मस्य प्राधान्यं, द्वितीये तु कर्मण एव। आद्ये हि चरिते आदर्शो, द्वितीये ह्रासः। प्रथमस्मिन् आदर्शबाहुल्यम्, अपरम् अस्मिस्तु व्यवहारप्राधान्यम् इति। महाकाव्यम्। संस्कृतमहाकाव्यानां विकासम् अभिलक्ष्य वक्तुं शक्यते यत् लौकिकसंस्कृतसाहित्ये काव्यरचनायाः प्रारम्भः महाकवि वाल्मीकिः सञ्जातः। वस्तुतः रामायणनामककाव्यम् उपजीव्यकाव्यं वर्तते। अस्य काव्यस्य आश्रयत्वेन अनेकानि काव्यानि कविभिः रचितानि। साम्प्रते उपलब्धसंस्कृतवाङ्मये महाकाव्यं पर्यायलोचनेन तेषां कालक्रमानुसारेण विकासः एव परिलक्ष्यते। कृतस्य प्रथमे शतके महाकाव्यानां प्रादुर्भावः अभवत् इति कृत्वा अश्वघोषात् कालिदासपर्यन्तं महाकाव्येषु विकासः परम्परायाः आरब्धः। कः पूर्ववर्ती इति कालविषये कतिपयेषु विद्वत्सु मतभेदाः सन्ति। तत्र परम्परावादी विद्वांसः कालिदासः पूर्ववर्ती इति मन्यते। समीक्षकाश्च स्वीकुर्वन्ति यत् कालिदासः चतुर्थशताब्द्याम् अभूत्, अतः अश्वघोषः पूर्ववर्ती इति। महाकाव्यं हि संस्कृतसाहित्यजगतः सर्वोत्कृष्टरत्नम्। अनेन हि अष्टाधिकसर्गेषु विभक्तेन भाव्यम्। अत्र हि एको नायकः शूरो वा क्षत्रियः, बहवो वा सद्वंशक्षत्रिया भूपा नायकाः। नायकेन हि धीरोदात्तप्रकृतिकेन भाव्यम्। शृङ्गारवीरशान्तानाम् एको अङ्गीरसः, अन्ये रसाः अङ्गान्येव। सर्वे अपि नाटकसन्धयः। वृत्तं त्वैतिहासिकं वा तदितरदपि सज्जनाश्रयं चतुर्णाम् एव वर्गाणां साधनं फलं तु तेष्वेकम्। आसीनमस्क्रिया वस्तुनिर्देशो वा प्रारम्भवाक्यं। सतां गुणसङ्कीर्तनं खलानां निन्दां च प्रतिसर्गं हि भाविसर्गकथा संसूचकम् अवसानं। यथा योगं सन्ध्या सूर्येन्दुरजनी प्रदोषध्वान्तवासर प्रातर्मध्याह्न मृगया शैलतुर्वनसागरसम्भोगविप्रलम्ब मुनि स्वर्गपुराध्वररणप्रयाणोपमयमन्त्रपुत्रोदयादयः साङ्गोपाङ्गं वर्णनीयाः। अस्य नाम वृत्तस्य कवेर्नायकस्य वा नाम्ना नाम। सर्गनाम तु सर्गोपादेयकथयैव। एतादृशलक्षणलक्षितं हि महाकाव्यं सौभाग्याय भवति। संस्कृतसाहित्यजगति महाकाव्यस्य विकासः कदा प्रभृत्यभूदिति तु न पार्यते निश्चयेन वक्तुम्। एतावदेव निश्चितं यत् वाल्मीकिर्हि लौकिकसंस्कृतसाहित्यस्य आदिकविरादिकाव्यञ्च
तस्य रामायणम्। अत्र हि सप्तकाण्डानि प्रतिकाण्डञ्च सर्गाः। अत्र हि नायको धीरोदात्तगुणान्वितः सद्वंशः क्षत्रियो रामः। अत्र हि वीरो मुख्यो रसः। शृङ्गारादयश्चान्य अङ्गानि फलस्य अस्य धर्मः। वस्तुनिर्देश एवस्य प्रारम्भवाक्यं यथा कौसलो नाम मुदितः स्फीतो जनपदो महान् निविष्टः सरयूतीरे प्रभूतधनधान्यवान्। रामायणं महाभारतं नाम महाकाव्यम् ऐतिहासिकमहाकाव्ये स्तः। अन्यः कुमारसम्भवं किरातार्जुनीयं नेषधीयचरितं रघुवंशमहाकाव्यम्। यद्यपि महाभारते अपि काव्यात्मकत्वं विलसत्येव तथापि न तथा तत्र काव्यलक्षणं घटते यथा रामायणे। तत्र हि बहवो नायकाः वस्तुनिर्देश एव प्रारम्भवाक्यं वीरो हि मुख्यो रसो जये शान्तो महाभारते। फलञ्च अस्य धर्म एव। अत्र हि पूर्वभागे युधिष्ठिराभिषेकान्ता कथा वीररसप्रधाना। उत्तरभागं समावेश्य तु शान्तरसस्य प्राधान्यम्। रामायणे अपि पूर्वकाण्डपर्यन्ता कथा वीररसप्रधाना। उत्तरकाण्डं समावेश्य तु करुणरसस्य प्राधान्यम्। रघुवंशमहाकाव्ये अनेकसां रघुवंशीत्पन्नां नृपाणां साङ्गोपाङ्गविवेचनं प्राप्ते। रामकृष्णदीनो कौरवपाण्डवादीनां च ऐतिहासिकपात्राणां जीवनवृत्तादिकं भूषम् अलभ्यते। तस्मात् एतेषां गृह्णानामपि ऐतिहासिकः स्वीकृतं स्यात्। पाश्चात्यविद्वांसः प्रतिपादयन्ति यत् संस्कृतसाहित्ये राष्ट्रीयभावनायाः समावेशः भूयते। तत्र ऐतिहासिकसामग्री हर्षचरितं प्रेमास्थानमाक्रमेव अस्ति। अपि च पद्मगुप्तपरिमलस्य नैव साशाङ्कचरितं महाकविकल्हणस्य राजतरङ्गिणी मूलरूपेण ऐतिहासिकं नैव सम्भावि। यतो हि तत्र तिथ्यादीनां क्रमः नैवोल्लिखितः। खण्डकाव्यं महाकाव्यस्यैकदेशानुवर्ती खण्डकाव्यं भवति। महाकाव्ये हि एकस्य वा एकाधिकानां नायकस्य नायकानां समग्रम् एव जीवनं चित्रितं भवति, काव्यसम्बद्धम्। खण्डकाव्ये तु तस्यैकदेश एव चित्रितो भवति। तेन खण्डकाव्यं हि वस्तुतो लघुकाव्यम् एव। यत्र हि महाकाव्ये जीवनस्य समग्रताया प्रसारस्तत्र खण्डकाव्ये जीवनस्य एकस्यैव पक्षस्य तन्मयता भवति। तेन हि खण्डकाव्यम् आकारेण प्रकारेण च महाकाव्य लघुतरं तु भवत्येव। अपि च महाकाव्ये जीवनस्य एकाधिकम् अपि पक्षं प्रस्तोतुं शक्यते। खण्डकाव्ये तु एक एव पक्षः उन्नीयते। अतो विस्तृतकलेवरान् महाकाव्याल्लघुकलेवरं हि खण्डकाव्यं सशक्ततरं प्रभावितरं च भवति। खण्डकाव्ये त एव महाकाव्यापेक्षया समधिकम् एव लालित्यं माधुर्यं च भवति। खण्डकाव्यं हि मुख्यतः
चतुर्विधं दृश्यते। शार्ङ्गारिकं, धार्मिकं, नैतिकं, साङ्ग्रहिकं च। यत्र कुत्र तु सर्वेषाम् एव पक्षाणां मिश्रणम् अपि दृश्यते। गद्यकाव्यं गद्यवृत्तगन्धी उत्कलिकाप्राय चूर्णक मुक्तकभेदेन चतुर्विधम् अस्ति। गद्ये लिखितं काव्यं गद्यकाव्यं। गद्यकाव्यं हि द्विविधं, कथा आख्यायिका च इति। तत्र कथा हि कविकल्पितवस्तु पात्रादिविषया यथा बृहत्कथा। आख्यायिका तु ऐतिहासिकवृत्ताधारा। कथा हि स्वयं नायकेन वान्येनापि कथिता भवति, यदा आख्यायिका तु स्वयं नायकेनैव कथिता भवति। आख्यायिका उत्सवासाख्येषु विभागेषु विभक्ता भवति। तत्र वक्त्रा परवक्तवृत्तप्रणीतपद्यान्यपि भवन्ति, किन्तु कथायां नैव। कथायां हि कन्याहरण, संग्राम, विप्रलम्भ, सूर्योदय, चंद्रोदय प्रभृति विषयाणां सुविस्तृतं वर्णनं भवति। आख्यायिकायां नैव। संस्कृतगद्यकाव्ये यथासम्भवम् एतेषां नियमानां पालनं कृतम् एव दृश्यते। चम्पूकाव्यं गद्यपद्यमयी काचित् चम्पूरित्यभिधीयते। अर्थात् गद्यपद्योभयस्वरूपं काव्यं चम्पूसंज्ञकम्। चम्पूकाव्ये सामान्यकथनं तु गद्येनैव कथ्यते, किन्तु विशेषकथनाय पद्यम् आश्रीयते। काव्यप्रकारोऽयं बहुशः प्रचलितः, सम्मानितश्च दृश्यते विद्वत्समाजे। सामान्यतस्तु गद्यकाव्ये अपि यत्र तत्र पद्यानाम् अपि समावेशस्तु भवति एव। यथा वासवदत्ता, हर्षचरित, कादम्बरी, दशकुमारचरित प्रभृति ग्रन्थेषु। तथापि तेषां हि चम्पूकाव्ये गणना नैव कृतास्ति। अनेनेदम् अवधेयं यत् केवलं गद्यपद्यमयरचना नैव चम्पूकाव्यत्वम् आप्नोति, किन्तु तत्र गद्यपद्यभागयोः समानभागो अपि आवश्यकः। यत्र हि गद्यं पद्यं च यथावश्यकं समानभागव्याप्त्वेन प्रयुक्तं तदेव काव्यं चम्पू इति। काव्यप्रकारकोऽयं कदा वा केन प्रारब्धः इति तु नैव ज्ञातुम् अधुनापि, किन्तु एतावत्तु निश्चितम् एव यदसौ विक्रम पूर्वकाले अपि लब्धप्रचारः आसीत् इति नामत एव स्मरति काव्यभेदम् इमं। तथापि चम्पूकाव्यस्य स्वतन्त्रग्रन्थरूपेण त्रिविक्रमभट्टस्य नलचम्पूर् एव प्रथमम् उदेति। ततश्च सोमप्रभसूरेः यशस्तिलकचम्पूः, हरिश्चन्द्रस्य जीवन्धरपुचम्पूः, भोजस्य रामायणचम्पूश्च केचन प्राचीनः चम्पूग्रन्थाः। विश्वगुणादर्शचम्पूः, मुक्ताचरित्रचम्पूः, आनन्दवृन्दावनचम्पूः, गोपालचम्पूः, आनन्दकन्दचम्पूः, द्रौपदी परिणयचम्पूः, नवरत्नावलीय चैवम् आद्याः सन्ति, प्रकाशिता अप्रकाशिताश्च।
सार्धद्विशताधिकाश्चम्पुग्रन्था इत्य एव।